ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ श्रीमहागणपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनाम् अभित्र्यवतु। वाग्दैव्यै नमः। गणेशाय नमः। सरस्वत्यै नमः। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय नमः। ॐ महादेवाय नमः। ॐ त्र्यम्बकाय नमः। ॐ त्रिपुरान्धकाय नमः। ॐ त्रिकाग्निकालाय नमः। ॐ कालाग्निरुद्राय नमः। ॐ श्रीनीलकण्ठाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सर्वेश्वराय नमः। ॐ सदाशिवाय नमः। ॐ शङ्कराय नमः। ॐ श्रीमन्महादेवाय नमः। ॐ नमः सोमाय च नमः। ॐ रुद्राय च नमः। ॐ नमस्ताम्राय च नमः। ॐ अरुणाय च नमः। ॐ नमः शङ्खाय च नमः। ॐ पशुपतये च नमः। ॐ नमः उग्राय च नमः। ॐ भीमाय च नमः। ॐ नमो अग्रेपदाय च नमः। ॐ धूरेपदाय च नमः। ॐ नमो हन्त्रे च नमः। ॐ हनीयसे च नमः। ॐ नमो वृक्षेभ्यो नमः। ॐ हरिकेशेभ्यो नमः। ॐ नमस्ताराय नमः। ॐ नमः शम्भवे च नमः। ॐ मयोभवे च नमः। ॐ नमः शङ्कराय च नमः। ॐ मयस्कराय च नमः। ॐ नमः शिवाय च नमः। ॐ शिवतराय च नमः। ॐ नमस्तीर्थ्याय च नमः। ॐ कूल्याय च नमः। ॐ नमः पार्याय च नमः। ॐ अवार्याय च नमः। ॐ नमः प्रतरणाय च नमः। ॐ उत्तरणाय च नमः। ॐ नमः आधार्याय च नमः। ॐ आलाध्याय च नमः। ॐ नमः षष्ट्याय च नमः। ॐ फेन्याय च नमः। ॐ नमः सिगत्याय च नमः। ॐ प्रबाह्याय च नमः। हर हर नमः पार्वतीपतये। ॐ नमः शिवाय। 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 हर हर नमः पार्वतीपतये।